हरि ओम। ज्ञानकाण्डम् अथ प्रथमोऽध्यायः चरितानुसन्धानम्। नौम्युदेति यदज्ञानाज्जगद्रज्वहि वत् पुनः यत्तत्त्वं मीलति ज्ञानां तं चिदानन्दसद्गुरुम्। भात्यनेकवदेकं सद्धि भेदादेकरूपया विदास्यैक्यं परं ब्रह्म तत्सत्यं दत्तसंज्ञितं। बोद्धुं भूत्वा त्रिपुत्रस्वपदरसपरान् दिव्ययोगेन बालान् दत्ताख्यः कार्तवीर्यं यदुमपि च समान् स्वाश्रितानुदधार। भूयोऽन्याञ्छ्रीपदाख्यः पुनरपि नृहरिः संज्ञया स्वीयभक्तान् कृष्णाभीमातटस्थो जयति परगुरुस्मर्तृगां येष दत्तः। योजो क्रियो स्पृहोऽप्येको बहुस्यामिति तृष्णया प्रकृत्या गुणमय्येदं ततानेशो जगत्प्रभुः। आब्रह्मस्तम्भपर्यन्तं देहबुद्धीन्द्रियात्मकं सृष्टं चराचरं तत्र संवित् पात्रं नरोत्तमः। इन्द्रियार्थे स्थितौ रागद्वेषौ येन जितौ स तु दैवी सम्पल्लभेन्मोक्षं तदर्थं सम्भवत्यजः। गाढं प्रियोऽस्य भगवांस्तस्यायमपि तादृशः। गुप्त्या अवतरत्यस्य लीलाधाम्नाप्यजोऽव्ययः। युगे युगेऽवतीर्यापि कार्यान्ते व्यसृजत्तनूः। एवं ब्राह्मेन्हि सम्प्राप्तो युगाष्टाविंशपर्ययः। दारुणेऽस्मिन् कलौ प्राप्ते ज्ञात्वा स्वांशांशजोतयः। दयो न इत्याविरासीद्दत्तस्तु भगवान् स्वयम्। सकृष्णामरजातीरविहारी लोकपावनीः भिक्ष्वात्मनात्र सल्लीलाः कृत्वा दृश्योऽस्ति तत्र हि। ओङ्कारोच्चारणं जातमात्रेण नयनं तथा स्वर्णतामयसोऽभ्यासमृतेऽपि ब्रह्मपाठनं तत्त्वोपदेशनं पित्रोर्बाल्ये तीर्थाटनं तथा योगाख्यापनसंन्यासवर्त्मसंस्थापनेऽन्यथा कथं भाव्यं द्राघरणं प्रतीपाचरणैरुजः। तथा वाचोऽपि विद्वत्ता दानं श्राग्विप्रदुर्गतेः हरणं त्रिस्थलीयात्राचरणं मृतजीवनं वशागोदोहनं विश्वरूपाविष्करणं यतौ। विद्वद्गर्वापहरणं निन्द्या स्याद्वेदवाचनं विश्वस्ताया अवैधव्यदानं कर्मप्रकाशनं। जरदेधः पल्लवतां नयनं निष्कलस्त्रियै
सुप्रजस्त्वार्पणं कुष्ठहरणं दृष्टिमात्रतः क्षणेष्टग्रामगमनं छिन्नसस्यविवर्धनम् इत्यादिकं कृतं दिव्यं करोति च करिष्यति भपार्थिवरजों वंशगणकाः सन्तु कुत्रचित् भूयो गणेयोरुगुणगुणान् गुणयितुं ह्यलम् लीलाप्रादुष्कृतगुणरूपो रूपो गुणोऽप्यरं श्रवसृत्या प्रविश्यान्तर्भक्तस्याघं धुनोत्यजः तदेकनिष्ठः पूतात्मा जीवन्मुक्तो भवेत्ततः निर्द्वन्द्वस्यारब्धभुजो देहः पततु वा न वा तत्राज्ञानसमुत्पन्नद्वन्द्वाभावः प्रवर्तते प्रारब्धान्ते स यात्येव कैवल्यं पदमुत्तमम् अयं हि ब्रह्मभूयाप्तिसत्पथो नाक्षिगोचरः मोहान्धानामसत्सङ्गविवेकानां कुसम्पदाम् कृतस्ववर्णाश्रमदृष्टकर्मा विद्वांसदिष्टो गुरुदेवभक्तः इहैव भुक्तिं च लभेत मुक्तिं संन्यास्यनेनैव पथा स योगी एवं सुवृत्तं महिमानमीशितुश्रुत्वास्य भीमामरजागमेययौ कश्चिद्भवभ्रष्टमनास्तु वन्गुरुं तप्तशरण्यं श्रितकल्पशाखिनं गणेशं शारदां नत्वा श्रीगुरुं नामधारकः द्विजस्तुष्टावघोरेऽत्र नृधाम्ना विश्रुतं हरिम् सर्वज्ञमां न जानीषे विश्वसाक्षिन्न चेक्षसे विलापो न श्रुतो विष्णो मम श्रुत्वाप्युपेक्षसे चेज्ञातेऽत्र क्व वैक्लव्यं कथं दैन्यं त्वयेक्षिते श्रुते चेच्छुक्कुतोऽप्यर्हा त्वय्युपेक्षादयानिधे सर्वदेवेश्वरोऽपि त्वं त्वं नोऽपि कुलदैवतं त्वां हित्वा कतमं याचे वेद्मीशं त्वापि वेत्सि मां सर्वोऽपि वेत्ति भूपं न भूपः सर्वं तथोचितम् अज्ञेतु त्वयि सर्वज्ञे कथं श्लाघ्यमिदं विभो न सेवकायादात्रेऽपि चेद्दास्यस्युचितं न तत् सेवेच्छुश्रीष किं दाता तद्वत्प्रत्युपकार्यपि ज्योतिर्द्योतमिहाब्दोऽम्बुसेवो नेर्पयति ध्रुवे पदं विभीषणे दात्रोर्दत्तं मे देह्यतः प्रियम् निधयस्तेऽनुगादास्यः सिद्धयश्रीस्तु किङ्करी तत्ते किं भगवन्देयं किं कार्यं परिपूर्णते
स्वसेवककुलं भूमौ पालयन्ति नृपा अपि कुतो मोपेक्षसे दीनं मत्पूर्वार्चितविश्वभृत देवेश मे पराधैश्चेदायास्यन्तर्विषादतां पत्ताडितार्भकैः किं नु प्रसूरुष्यति मानुषी जीवनं पितरौ यत्र भिन्ना वन्यतराच्छिशोः त्वं तु भयं मे किं कार्यं निर्घृणे विश्वभृत् त्वयि साहसं कुरु मेत्युक्त्वा यथा दारुभिनत्तिभिः तथा साहजिकैर्दोषैर्निन्दाम्यं हः करोम्यहम् आघे पुण्यवतः प्रोक्तं प्रायश्चित्तमवेक्ष्य माम् आरात्पलायते भीत्या शार्दूलमिव शृङ्गिणी मालिन्यदोषभीत्या तु माशराशेः पृथक् किमु कार्यं जपो मदङ्गाघात् किं करोति पृथग्घरे मादृक्पापहरे नास्ति भवादृङ्नास्ति पापः पाह्यनन्याश्रयं दीनं त्यक्त्वौदासीन्यमीश मां द्रवन्त्यपि शिला श्रुत्वा मद्विलापं दयानिधे कारुण्यं ते कुतो यातम् म्रियमाणं न वेत्सि यत् एवं विलाप्य मार्गेऽसौ गुरुध्यानैकतानहृत तस्थौ प्रायोपवेशेन दैवात् स्वप्नस्तदाभवत् धेनुर्वत्सं यथोपैति भगवान् भक्तवत्सलः प्राप्यावधूतवेषेण स्वप्ने मुं पर्यतोषयत् इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे चरितानुसन्धानं नाम प्रथमः अवधूतचिन्तन श्रीगुरुदेवदत्त